ॐ सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। किमभूत्? श्लोकस्य ग्रन्थस्य मङ्गलश्लोकौ पठामः। खानिलाग्न्यब्धरित्र्यन्तं स्रक्फणीवोद्गतं यतः ध्वान्तच्छिदे नमस्तस्मै हरये बुद्धिसाक्षिणे। अलब्ध्वातिशयं यस्माद्व्यावृत्तास्तमबाधयः गरीयसे नमस्तस्मै अविद्याग्रन्थिभेदिने। इदानीं त्रयोदशः श्लोकः अस्माभिर्विचारितः इति मन्ये। इदानीं चतुर्दशः श्लोकः। यावन्त्यश्चेह विद्यन्ते श्रुतयः स्मृतिभिः सह विदधत्युरुयत्नेन कर्मातो भूरि साधनम्। पूर्वपक्षी आदौ ज्ञानम् अभ्युपेत्य कर्मैव मोक्षसाधनम् इत्यवादीत्। इदानीं स एव पूर्वपक्षी ज्ञानं निराकरोति। आत्मज्ञानं नाम किमपि नास्ति इत्येतदधुना प्रतिपाद्यते। अभ्युपेत्यैवमुच्यते। एवम् इत्युक्ते यत् त्रयोदशश्लोकपर्यन्तमुक्तं तत् ज्ञानम् अस्तीत्येतद् अभ्युपेत्य उक्तं भवति, न तु यथावस्थितात्मवस्तुविषयं ज्ञानमस्ति। यथावस्थितात्मवस्तुविषयं ज्ञानं न अस्ति। आत्मयाथार्थ्यविषयं ज्ञानं नास्ति। तादृशं ज्ञानमेव नास्ति। कुतः? तत्प्रतिपादकप्रमाणाभावात्। आत्मज्ञानप्रतिपादकं किमपि प्रमाणं नास्ति इति। तदेव अस्मिन् श्लोके प्रतिपाद्यते। यावन्त्यश्चेह विद्यन्ते श्रुतयः स्मृतिभिः सह। इह अस्मिन् लोके स्मृतिभिः सह यावन्त्यः श्रुतयः विद्यन्ते, सर्वाः अपि श्रुतयः सर्वाभिः स्मृतिभिः सह
ताः सर्वाः अपि उरुयत्नेन इत्युक्ते महता प्रयत्नेन महता श्रमेण कर्म एव विदधति इत्युक्ते कर्मणि एव श्रुतीनां सर्वासां तात्पर्यम्। ज्ञाने स्मृतीनां श्रुतीनां वा तात्पर्यं नास्ति, कर्मणि एव तेषां तात्पर्यम्। तस्मात् अतः कर्म भूरि साधनम्। अतः कर्म एव भूरि साधनम्। भूरि साधनम् इत्युक्ते पुष्कलं साधनम् इत्यभिप्रायः। मोक्षाय कर्म एव पर्याप्तं साधनं भवति, ज्ञानं तस्य साधनमेव न भवति। वस्तुतः ज्ञानम् इति नास्त्येव। यदि ज्ञानमेव नास्ति तर्हि ज्ञानं साधनं कथं भवितुमर्हति? न भवत्येव। कर्म एव साधनत्वेन विहितं वर्तते, तस्मात् कर्म एव साधनं भवति। कर्मैव साधनम्। अन्यत् साधनं केनचित् प्रमाणेन विहितमेव नास्ति। एतदपि पूर्वं दृष्टमेव, अग्रे पश्यामः। स्यात् प्रमाणासंभवो भवदपराधात् इति चेत् इदानीं सिद्धान्ती पूर्वपक्षिणं पृच्छति। यः प्रमाणाभावः पूर्वपक्षिणा उक्तः, सः प्रमाणाभावः वस्तुतः दोषो नास्ति। सिद्धान्ती ब्रूते वस्तुतः तादृशः दोषो नास्ति। प्रमाणाभावः पूर्वपक्षिणः अपराधः भवदपराधात् इत्युक्ते पूर्वपक्षी दोषेण एवं चिन्तयति, प्रमाणं नास्ति इति। पूर्वपक्षिणः ईदृशः भ्रमो जातः, प्रमाणं नास्ति इति। अत्र व्याख्यानं दृश्यताम्। वेदानां शक्तितात्पर्यापरिज्ञानविजृम्भितमिदं प्रमाणाभाववचनम् इति शङ्कते। वेदानां शक्तितात्पर्यपरिज्ञान अपरिज्ञानविजृम्भितम्। पूर्वपक्षी वेदान्तस्य, वेदस्य वा वेदपूर्वस्य वा वेदान्तस्य वा तात्पर्यं सम्यक् नावगच्छति। यद्यपि तेन वेदाः पठिताः, तथापि तेन वेदस्य तात्पर्यं सम्यक् नावगतं। तस्मात् पूर्वपक्षी प्रमाणमेव नास्ति इति मन्यते इति सिद्धान्ती आशङ्कते। स्यात् प्रमाणेति, स्यात् प्रमाणासंभवो भवदपराधादिति चेत् इति। वस्तुतः प्रमाणम् अस्ति इति सिद्धान्ती ब्रूते। वस्तुतः प्रमाणं वर्तते, किन्तु भवतः दोषः अयं यद्भवान् प्रमाणमेव नास्ति इति चिन्तयति। एतदुत्तरत्वेन उत्तरश्लोकम् अवतारयति। एतस्य सिद्धान्तिनः चोद्यस्य उत्तरत्वेन पूर्वपक्षी अग्रिमं श्लोकम् अवतारयति। पूर्वपक्षी श्लोकं न अवतारयति, पूर्वपक्षिणः अभिप्रायं प्रकटयन् ग्रन्थकर्ता अग्रिमं श्लोकम् अवतारयति। तन्न इति, तन्न पूर्वपक्षी ब्रूते। तन्न अस्माकं कोऽपि दोषो नास्ति।
यतः कुतः एवं न अस्माकं दोषो नास्ति इति पूर्वपक्षी ब्रूते। श्लोकं पठामः। यत्नतो वीक्षमाणोऽपि विधिं ज्ञानस्य न क्वचित् श्रुतौ स्मृतौ वा पश्यामि विश्वासो नान्यतोऽस्ति नः। पूर्वपक्षी ब्रूते मया ज्ञानस्य किमपि प्रमाणम् अस्ति वा न वा इति सम्यक् परिशीलितं प्रयत्नेन सर्वप्रयत्नेन मया परीक्षितं। श्रुतयः परीक्षिताः, तथापि क्वचित् ज्ञाने प्रमाणं न पश्यामि। आत्मज्ञानम् अस्ति इत्यत्र किमपि प्रमाणम् अहं न पश्यामि। इत्युक्ते तत्र श्रुतेः तात्पर्यं श्रुतेः तत्र तात्पर्यं भवितुमर्हति इत्येतदपि मया न अवगन्तुं शक्यते। प्रत्युत श्रुतेः आत्मज्ञाने तात्पर्यं नास्ति इत्येव सम्यक् परीक्षणपूर्वकं मया अवगम्यते इति पूर्वपक्षी ब्रूते। यत्नतो वीक्षमाणे अपि, यत्नतः प्रयत्नतः परीक्ष्यमाणे अपि ज्ञानस्य विधिं श्रुतौ स्मृतौ वा क्वचित् न पश्यामि। श्रुतौ वा स्मृतौ वा क्वचित् कस्मिंश्चिदपि कस्यांश्चिदपि श्रुतौ स्मृतौ वा ज्ञानस्य विधिं न पश्यामि। ज्ञाने किमपि विधिर्नास्ति। यद्यपि केचन विधयः ज्ञानं विदधन्तः इव दृश्यन्ते, तथापि वस्तुतः ते आत्मयाथात्म्यज्ञानविषयकाः विधयः इत्यभ्युपगन्तुं न शक्यते। आत्मज्ञानविधायकाः विधयस्ते इति अस्माभिरभ्युपगन्तुं न शक्यते इत्येतत् पूर्वपक्षिणः आशयः। तदेव अग्रे व्याख्याने स्पष्टीभविष्यति। अध्ययनविधिपरिगृहीतानां वैदिकशब्दानां निष्प्रयोजतानुपपत्तेः प्रयोजनस्य च प्रवृत्तिनिवृत्तिसाध्यत्वात् प्रवृत्तिनिवृत्त्योश्च क्रियाविषययोः परिनिष्पन्ने वस्तुनि असंभवात् सिद्धार्थे वेदान्तानां तात्पर्यं न संभवति इत्याह। व्याख्याता पूर्वपक्षिणः अभिप्रायं प्रकटयति। अध्ययनविधिपरिगृहीतानां वैदिकशब्दानां ये वैदिकाः शब्दाः सन्ति ते सर्वेपि अध्ययनविधिपरिगृहीता भवन्ति। इत्युक्ते स्वाध्यायोऽध्येतव्यः इति अध्ययनविधिर्वर्तते। वेदाध्ययनं करणीयम् इति विधिः। एतम् अध्ययनविधिं श्रुत्वा कश्चन स्वाध्यायम् इत्युक्ते स्वशाखाम् अधीते, आचार्यमुखात् स्वशाखाम् अधीते, एवम् अध्ययनविधिपरिगृहीतं भवति। अध्ययनविधिपरिगृहीताः भवन्ति वैदिकशब्दाः।
एतादृशाः वैदिकशब्दाः निष्प्रयोजना न भवितुमर्हन्ति। यदि अध्ययने विधिरस्ति स्वाध्यायोऽध्येतव्यः इति, सः विधिरपि निष्प्रयोजनो न भवितुमर्हति। तस्य किमपि प्रयोजनं स्यात्। प्रयोजनम् अनुद्दिश्य मन्दोऽपि न प्रवर्तते। तथैव प्रमाणभूताः वेदाः निष्प्रयोजनं किमपि न विदध्युः। तस्मात् निष्प्रयोजनतानुपपत्तेः एतेषां वैदिकशब्दानां निष्प्रयोजनता न उपपद्यते। तस्मात् सर्वेषामपि वैदिकशब्दानां किञ्चित् प्रयोजनं स्यात्। सर्वेषामपि वेदवाक्यानां किञ्चित् प्रयोजनं स्यात्। किन्तु प्रयोजनं कस्य दृश्यते? कस्य प्रयोजनं दृश्यते इति चेत् प्रयोजनस्य च प्रवृत्तिनिवृत्तिसाध्यत्वात्। यदि काचित् प्रवृत्तिर्भवति तस्य प्रयोजनं दृश्यते। प्रवृत्तेर्वा निवृत्तेर्वा प्रयोजनं दृश्यते। यदि केनचित् काचित् प्रवृत्तिः क्रियते तस्य किञ्चित् प्रयोजनं भवति। यदि किञ्चित् काचित् निवृत्तिः क्रियते एतत् न करोमि इति निवृत्तिम् अनुतिष्ठति। यथा सुरापानं न करोमि इति कश्चन सुरापानान् निवर्तते। एतस्य प्रयोजनं वर्तते वा न वा? प्रयोजनं वर्तते। सुरापानं न क्रियते चेत् तस्य प्रयोजनं दृश्यते। स्वास्थ्यलाभः प्रयोजनं स्यात्। मत्तताभावः प्रयोजनं स्यात्। एवं बहूनि प्रयोजनानि सन्ति तस्य। सुरापानां निवृत्तिः, कलञ्जभक्षणां निवृत्तिः, एवं निवृत्तेः प्रयोजनम् अस्माभिर्दृश्यते। अपि च प्रवृत्तेः प्रयोजनं दृश्यते। केनचित् किञ्चित् कर्म अनुष्ठीयते, तस्य प्रयोजनं दृश्यते, प्राप्यमाणं दृश्यते। किन्तु प्रवृत्तिनिवृत्तिसाध्यत्वात् प्रयोजनं यत्किञ्चिदपि प्रयोजनं प्रवृत्तिनिवृत्तिसाध्यं भवति। प्रवृत्त्या वा निवृत्त्या वा प्रयोजनं साध्यं भवति। यदि प्रवृत्तिरपि नास्ति निवृत्तिरपि नास्ति तर्हि प्रयोजनं नास्ति। यदि मया किञ्चित् अवगम्यते तेन मम काचित् प्रवृत्तिर्न भवति, निवृत्तिरपि न भवति इति चेत् तस्याः अवगतेः किमपि प्रयोजनं नास्ति। प्रवृत्तिनिवृत्त्योश्च क्रियाविषययोः इयं प्रवृत्तिः निवृत्तिश्च क्रियाविषये स्तः। काचित् क्रियायां कस्याश्चित् क्रियायां प्रवृत्तिर्भवति अस्माकम्, अपि च कस्याश्चित् क्रियायाः अस्माकं निवृत्तिः स्यात्। यथा सुरापानरूपा काचित् क्रिया वर्तते, सुरापानरूपा क्रिया वर्तते, तस्याः क्रियायाः
अस्माकं निवृत्तिर्भवति। अपि च अग्निहोत्रादिरूपा काचित् क्रिया स्यात्, पूजारूपा काचित् क्रिया स्यात्, दानरूपा काचित् क्रिया स्यात्, तस्यां क्रियायाम् अस्माकं प्रवृत्तिर्भवति इति कृत्वा प्रवृत्तिनिवृत्ति क्रियाविषये भवतः। क्रियाविषया काचित् प्रवृत्तिर्भवति इत्युक्ते क्रिया एव प्रवृत्तेः निवृत्तेश्च क्रिया एव विषयो भवति। प्रवृत्तिनिवृत्त्योश्च क्रियाविषययोः परिनिष्पन्ने वस्तुनि असम्भवात्। यत् परिनिष्पन्नं वस्तु वर्तते आत्मतत्त्वम्, आत्मतत्त्वं परिनिष्पन्नं वस्तु। परिनिष्पन्नम् इत्युक्ते सिद्धं वस्तु इत्यर्थः। सिद्धे वस्तुनि प्रवृत्तिर्वा निवृत्तिर्वा न भवति। प्रवृत्तिर्वा निवृत्तिर्वा कस्मिन् भवति इति चेत् क्रियायां भवति। अक्रियाभूते अक्रियारूपे परिनिष्पन्ने वस्तुनि प्रवृत्तिर्वा निवृत्तिर्वा न भवितुमर्हति। तस्मात् सिद्धार्थे वेदान्तानां तात्पर्यं न संभवति। सिद्धार्थे, परिनिष्ठितार्थे, परिनिष्पन्नार्थे, परिनिष्पन्नं परिनिष्ठितम् इत्युक्ते सिद्धम् इत्यभिप्रायः। सिद्धार्थे वेदान्तानां तात्पर्यं न संभवति इत्युक्ते क्रियायाम् एव वेदान्तानां तात्पर्यम् इत्यभिप्रेतं भवति। इत्याह यत्नतः इति अयम् अस्य श्लोकस्य अभिप्रायः यदेतावत्पर्यन्तम् उक्तम्। यत्नतः इति यत्नतो वीक्षमाणोऽपि, वीक्षमाणेऽपि इति मया पठितमिति मन्ये पूर्वं। वीक्षमाणोऽपि, यत्नतो वीक्षमाणोऽपि विधिं ज्ञानस्य न क्वचित्। भूयोऽपि पठामः। यत्नतो वीक्षमाणोऽपि विधिं ज्ञानस्य न क्वचित्। श्रुतौ स्मृतौ वा पश्यामि विश्वासो नान्यतोऽस्ति नः। विश्वमाणेऽपि वीक्षमाणोऽपि इति। अहं यत्नतः वीक्षमाणः अपि श्रुतौ स्मृतौ वा क्वचित् ज्ञानस्य विधिं न पश्यामि। अन्यतः नः विश्वासः न अस्ति इत्यन्वयः। व्याख्यानं यत्नतः इत्युक्ते तात्पर्यतः इत्यभिप्रायः। अत्र यत्नतः इत्युक्ते मया प्रयत्नः अनुष्ठीयते इत्येव अभिप्रायः न। तात्पर्यतः, शास्त्रस्य तात्पर्यं किम् इति वीक्षमाणः, परीक्षमाणः, पर्यालोचयन् अपि ज्ञानस्य विधिम् इत्युक्ते विज्ञानविषयं विधिं न पश्यामि।
शास्त्रे ज्ञानविषयः कश्चित् विधिर्वर्तते इत्येतत् नाहं द्रष्टुं शक्नोमि। तर्हि कश्चन एवं पृच्छेत्, विधिर्नास्ति इति कथं भवता अभ्युपगन्तुं शक्यते? द्रष्टव्यः आत्मा वा अरे द्रष्टव्यः, श्रोतव्यो मन्तव्यो निदिध्यासितव्यः इति ज्ञानविषयः विधिर्वर्तते। आत्मेत्येवोपासीत इत्येतादृशाः ज्ञानविषयाः विधयः सन्ति इति कश्चन ब्रूयात्, तदा सः परिह्रियते। द्रष्टव्यः इत्यादि वाक्यं पश्यन्नपि द्रष्टव्यः इत्यादि वाक्यं वर्तते इत्येतदहं जानामि इति पूर्वपक्षी ब्रूते। तदपि मया दृष्टं, तादृशं वाक्यं मया दृष्टं, मया अवगम्यते। द्रष्टव्यः इत्यादि वाक्यं पश्यन्नपि, यद्यपि द्रष्टव्यः इत्यादि वाक्यं वर्तते, तथापि प्रदर्शितप्रयोजकपर्यालोचनया न पश्यामि। प्रदर्शितप्रयोजकपर्यालोचनया विधौ किञ्चित् प्रयोजकं किञ्चिदपेक्षते। प्रयोजकं किम् इत्युक्ते यत् पूर्वमुक्तम्। यदि विधिर्वर्तते तस्य किञ्चित् फलं स्यात्, किञ्चित् प्रयोजनं स्यात्। अत्र परिनिष्ठितस्य वस्तुनः ज्ञाने, सिद्धस्य वस्तुनः ज्ञाने किमपि प्रयोजनं नास्ति इति कृत्वा यदि द्रष्टव्यः इत्यादि वाक्यं यदि आत्मज्ञानं विदधाति तर्हि तस्य किमपि प्रयोजनं न स्यात्। अस्तु आत्मज्ञानं, तेन किं प्रयोजनं भवति? किमपि प्रयोजनं नास्ति खलु। आत्मा वा अरे द्रष्टव्यः, मया दृष्टं, किं प्रयोजनं प्राप्तं? न किञ्चित् प्रयोजनं प्राप्यते। सिद्धवस्तुनः ज्ञानेन किमपि प्रयोजनं नास्ति। तस्मात् अयं विधिः आत्मज्ञानविषयकः इति अभ्युपगन्तुं न शक्यते इत्यभिप्रायः। तस्मात् न पश्यामि, तस्मात् यद्यपि द्रष्टव्यः इत्यादि वाक्यं वर्तते, तथापि तादृशं वाक्यम् आत्मज्ञानविषयकम् इति नाहं पश्यामि, नाहम् अवगन्तुं पारयामि। तर्हि द्रष्टव्यः इत्यादीनां का गतिः इति चेत् एते विधयः स्वतन्त्रा न भवन्ति, किन्तु व्याख्याने कर्मप्रवृत्तिहेतुभूतकर्त्रात्मज्ञानविधिपरत्वात् द्रष्टव्यः इत्यादीनां विधीनां कर्मप्रवृत्तिहेतुभूतकर्त्रात्मज्ञानविधिपरत्वात् एतानि वाक्यानि कर्तृभूतस्य आत्मनः ज्ञानं विदधति। इत्युक्ते कर्मशेषतया एते स्वतन्त्रा विधयो न भवन्ति, अपि च आत्मनः याथात्म्यं न विधीयते, किन्तु कर्मप्रवृत्तिहेतुभूतः यः कर्ता वर्तते, कर्मप्रवृत्तिहेतुभूतं यत् कर्त्रात्मज्ञानं वर्तते, कर्ता स्वं जानाति चेदेव सः कर्म कर्तुं पारयति। अहं कर्ता इति कर्ता आत्मा ज्ञातव्यो भवति।
आत्मा इत्युक्ते सच्चिदानन्दरूपः आत्मा न ज्ञातव्यो भवति। तादृशः आत्मा एतैर्नाङ्गीक्रियते। किन्तु कर्तृभोक्तृरूपः परलोकगामी आत्मा अहम्, तादृशः अहं कर्म करोमि, तस्य फलं चानुभविष्यामि इत्येवं तेन आदौ अवगन्तव्यं भवति। तादृशस्य ज्ञानस्य विधायकं भवति इदं वाक्यम्, आत्मा वा अरे द्रष्टव्यः इत्यादि रूपम् इत्यभिप्रायः। तस्मात् एतेषां विधीनां का गतिरित्युक्ते एते विधयः कर्मशेषाः भवन्ति, न तु स्वतन्त्रा विधयः। स्वातन्त्र्येण एते विधयः शुद्धस्य आत्मनः ज्ञानं न विदधति, किन्तु कर्मशेषभूतस्य आत्मनः ज्ञानमेव एतानि वाक्यानि विदधति इत्यभिप्रायः। तस्मात् मोक्षसाधनज्ञानविषयत्वाभावात् एतेषां विधीनां द्रष्टव्यः इत्यादीनां विधीनां मोक्षसाधनज्ञानविषयत्वं नास्ति। एते विधयः कर्मशेषभूताः भवन्ति। श्रुतिस्मृतिनिरपेक्षाणामपि मोक्षाय ज्ञाने प्रवृत्तिः सौगतादेर्दृश्यते इत्यत्र आह। इदानीं कश्चन एकदेशी पृच्छति, यद्यपि विधिर्नास्ति तथापि विधिं विनैव आत्मज्ञाने प्रवृत्तिः कुतो न स्यात्। विधिं विना एव आत्मज्ञानम् अस्तीति कुतो नाङ्गीक्रियते? कैश्चित् तथा अङ्गीक्रियते। कैः इत्युक्ते सौगतादेः। सौगताः इत्युक्ते बौद्धाः, बौद्धानां जैनानां च श्रुतिस्मृतिनिरपेक्षाणामपि एते जनाः श्रुतिं वा स्मृतिं न वा प्रमाणत्वेन नाङ्गीकुर्वन्ति। श्रुतिप्रमाणं न अङ्गीकुर्वन्ति, नास्तिका भवन्ति बौद्धाः जैनाश्च। तथापि मोक्षाय ज्ञाने प्रवृत्तिः तेषां दृश्यते। ते अपि वेदप्रमाणम् अनङ्गीकुर्वद्भिरपि तैः मोक्षार्थं ज्ञानमिष्यते, ज्ञानाय प्रवृत्तिरपि तेषां भवति। तस्मात् शौतं विधिं विना अपि ज्ञाने प्रवृत्तिः कुतो न स्यात् इति एकदेशी पृच्छति। तत्र पूर्वपक्षी ब्रूते विश्वास इति। विश्वासो नान्यहेतुकः। अयं पूर्वपक्षी वेदमेव परमं प्रमाणं मनुते। तस्मात् यदि वेदे विधिर्नास्ति, वेदः ज्ञानं न विदधाति, तर्हि अन्यत् किमपि अस्माभिः प्रमाणत्वेन नाङ्गीक्रियते इति पूर्वपक्षी ब्रूते। व्याख्यानं पठ्यताम्। वेदप्रमाणानुसारिणाम् अस्माकं वयं वेदप्रमाणानुसारिणः। तस्मात् श्रुतिस्मृतिव्यतिरेकेण न प्रवृत्तिः। यदि श्रुतौ वा स्मृतौ वा प्रमाणं नास्ति, श्रुतेः स्मृतेश्च अस्मिन् तात्पर्यं नास्ति, तर्हि अस्माकं तत्र प्रवृत्तिरपि न स्यात्। श्रुतिविरुद्धं किञ्चिदस्माभिर्नाङ्गीक्रियते। श्रुत्या अनभिप्रेतम् अस्माभिः किमपि नाङ्गीक्रियते। इतरप्रवृत्तेः भ्रान्तिमूलकतया या इतरेषां ज्ञाने प्रवृत्तिर्दृश्यते,
श्रुतिम् अनंगीकुर्वद्भिः श्रुतम् अनंगीकुर्वतां या प्रवृत्तिर्दृश्यते ज्ञाने बौद्धादीनां तेषां भ्रान्तिमूलकत्वं भवति। ते भ्रान्ताः सन्ति। तस्मात् तेषां प्रवृत्तिः प्रामाणिकी इति अस्माभिर्नाभ्युपगन्तुं शक्यते। प्रामाणिकत्वानङ्गीकारादित्यर्थः। तेषां प्रवृत्तिः प्रामाणिकी इति अस्माभिरभ्युपगन्तुं न शक्यते। भ्रान्तिमूला अपि कदाचित् प्रवृत्तिर्भवति। यथा ऊषरभूमौ जलं वर्तते इति चिन्तयन् भ्रान्तः कश्चन जलार्थं तत्र गच्छेत्, तत्र धावेत्। ईदृशी प्रवृत्तिः भ्रान्तिमूला भवति। सः तत्र जलार्थं गच्छति इति कश्चिदन्यः तत्र जलम् अस्तीति वक्तुं न शक्नोति। कुतः? तस्य प्रवृत्तिः अप्रामाणिकी भवति, भ्रान्तिमूला भवति। तथैव एतेषां बौद्धादीनां या ज्ञाने प्रवृत्तिर्दृश्यते इयमपि भ्रान्तिमूला एव भवति इत्यभिप्रायः। स्यात् प्रवृत्तिरन्तरेणापि विधिं मूले स्यात् प्रवृत्तिरन्तरेणापि विधिं लोकवत् इति चेत् कदाचित् विधिम् अन्तरेणापि प्रवृत्तिर्भवति। इदानीं सौगतादीनां प्रवृत्तिः प्रमाणमिति नोच्यते। तत्र प्रमाणम् इति नोच्यते सौगतादीनां प्रवृत्तिः। किन्तु लोके कदाचित् विधिं विना अपि प्रवृत्तिर्दृश्यते। यथा भोजनार्थम् अस्माकं प्रवृत्तिर्भवति। मया भोजनं करणीयम् इति कथं निश्चीयते? तत्र विधिर्वर्तते वा? भोक्तव्यम् इति। अहरहर् भोक्तव्यम् इति विधिर्नास्ति। अहरः सन्ध्यामुपासीत इति विधिर्वर्तते। तस्मात् तत्र विधिपूर्विका प्रवृत्तिर्भवति सन्ध्यावन्दनादिषु कर्मसु। किन्तु अत्र भोजनादिषु अस्माकं प्रवृत्तिः कथं भवति? विधिपूर्विका न भवति। विधिम् अन्तरेण एव अन्वयव्यतिरेकाभ्यां वयं निश्चिनुमः। किं निश्चिनुमः? भोजने कृते सति क्षुन्निवृत्तिर्भवति। भोजने सति क्षुन्निवृत्तिः भवति। भोजनाभावे क्षुन्निवृत्तिर्न भवति इति अन्वयव्यतिरेकद्वारा अस्माभिः भोजनम् एव क्षुन्निवृत्तेः साधनम् इति निश्चितं वर्तते। विधिं विना एव भोजने क्षुन्निवृत्तिसाधनत्वं निश्चित्य वयं भोजनादिषु प्रवर्तामहे। तस्मात् इदानीं सिद्धान्ती पूर्वपक्षिणं पृच्छति, स्यात् प्रवृत्तिः अन्तरेणापि विधिं विना अपि ज्ञाने प्रवृत्तिः स्यात्। कथं? लोकवत्। यथा लोके कस्यचित् साधनत्वम् अन्वयव्यतिरेकाभ्यां निश्चीयते,
तथैव ज्ञाने अपि मोक्षसाधनत्वं विधिं विना एव अन्वयव्यतिरेकाभ्यां कुतो न निश्चेतुं शक्यते इति अस्य अभिप्रायः। तदा पूर्वपक्षी ब्रूते तन्न एतदपि न भवति। यतः कुतो न भवति, कुतः अन्वयव्यतिरेकाभ्यां निश्चयः न स्यात्, यतः यस्मात्। श्लोकं पठामः। अंतरेण विधिं मोहात् यः कुर्यात् साम्परायिकम् न तत्स्यादुपकाराय भस्मनीव हुतं हविः। दृष्टप्रयोजन या क्रिया वर्तते अथवा दृष्टप्रयोजनं यत् साधनं वर्तते तत्र अन्वयव्यतिरेकाभ्यां साधनत्वम् अस्माभिर्निश्चेतुं शक्यते। यदि तस्य प्रयोजनं लौकिकं भवति, दृष्टं भवति, यथा क्षुन्निवृत्तिः, भोजनस्य यत् फलं वर्तते क्षुन्निवृत्तिरूपं तत् दृष्टं फलं, तत्र अस्माभिः अन्वयव्यतिरेकाभ्यां साधनत्वं निश्चेतुं शक्यते। किन्तु यत् फलम् अदृष्टं भवति, परलोके प्राप्यमाणं यत् फलं वर्तते, मरणादूर्ध्वं प्राप्यमाणं यत् फलं वर्तते, तत्र अन्वयव्यतिरेकाभ्यां निश्चयः न संभवति। इदं कर्म क्रियते चेत् मया स्वर्गः प्राप्यते, येन इदं कर्म कृतं तेन स्वर्गः प्राप्तः, येन इदं कर्म नानुष्ठितं तेन स्वर्गो न प्राप्तः इति अन्वयव्यतिरेकाभ्यां निश्चेतुं शक्यते किम्? न शक्यते। कुतः? तद्दृष्टं नास्ति खलु। कः स्वर्गं गच्छति, कः स्वर्गं न गच्छति इत्येतदस्माभिर्द्रष्टुं न शक्यते। तस्मात् यस्य कर्मणः, यस्य साधनस्य फलम् अदृष्टं भवति तत्र श्रुतयः एव प्रमाणं भवति, शास्त्रमेव अस्माकं प्रमाणं भवति। अदृष्टफलसाधनभूते कर्मणि शास्त्रमेवास्माकं प्रमाणं भवति। तत्र अन्वयव्यतिरेकादिकं प्रमाणं न भवितुमर्हति। तस्मात् तत्र विधिरेव अपेक्षितो भवति इत्यभिप्रायः। विधिं विना तस्य साधनत्वं निश्चेतुं न शक्यते। यः श्लोकस्य अन्वयः, यः विधिम् अन्तरेण साम्परायिकं कुर्यात्, विधिम् अन्तरेण मोहात् साम्परायिकं कुर्यात्, तत् उपकाराय न स्यात्, भस्मनि हुतं हविः इव। तत् भस्मनि हुतं हविः इव उपकाराय न स्यात् इत्यन्वयः। विधिम् अन्तरेण इत्युक्ते विधिं विना एव साम्परायिकं कुर्यात्। साम्परायिकम् इत्युक्ते परलोके यत् फलं वर्तते तस्य प्राप्तेः साधनम्, परलोकफलप्राप्तेः साधनम्। पारलौकिकफलं कर्म साम्परायिकम् इत्युच्यते। यत्कर्म
यत् कर्म इत्युक्ते यत् साधनं कर्म वा ज्ञानं वा यत् साधनं परलोके फलं प्रयच्छति तत् सांपरायिकम् इत्युक्तम्। कठोपनिषदि वर्तते खलु न सांपरायः प्रतिभाति बालं प्रमाद्यन्तं वित्तमोहेन मूढम् इत्यादि। सांपरायिकम् इत्युक्ते परलोकफलप्रदं कर्म साधनं। मोहात् कुर्यात् अयं विधिम् अंतरेण एव मोहात् मोहादित्युक्ते भ्रान्त्या इदं साधनं मम किञ्चित् परलोकफलं प्रयच्छति इति भ्रान्तः सन् किञ्चित् प्रमाणं विनैव सांपरायिकं कर्म अनुतिष्ठति। किञ्चित् कर्म परलोकं जनयति परलोकफलं जनयति इति। यथा केचन म्लेच्छाः कर्म कुर्वन्ति अन्यान् जनान् हत्वा वयं परलोकं प्राप्स्यामः इति म्लेच्छाः केचन चिन्तयन्ति। तादृशं कर्म मोहात् कुर्वन्ति ते। न तत्स्यादुपकाराय एतादृशं कर्म उपकाराय न भवति। वस्तुतः तस्य किमपि फलमेव न स्यात्। कुतो न स्यात्? फलम् अस्ति इत्यत्र किं प्रमाणं? प्रमाणमेव नास्ति, मोहादेव क्रियते। केनचित् भ्रान्तेन उक्तं श्रुत्वा तैः तथा अनुष्ठीयते। भस्मनीव हुतं हविः यथा भस्मनि हुतं हविः प्रयोजनाय न कल्पते। हविः कुत्र होतव्यम् इत्युक्ते अग्नौ होतव्यं भवति। यदि भस्मनि हविर्दीयते हविः क्षिप्यते तर्हि तस्य प्रयोजनं न भवति। व्याख्यानं ज्ञानात् अज्ञाननिवृत्तेः अन्वयव्यतिरेकसिद्धत्वात् किमत्र विधिना इत्याशंक्य। इदानीम् एकदेशी शंकते ज्ञानात् अज्ञाननिवृत्तेः अन्वयव्यतिरेकसिद्धत्वात्। ज्ञानात् अज्ञानं निवर्तते इत्येतत् अन्वयव्यतिरेकाभ्यां सिद्धं भवति। तस्मात् किमत्र विधिना? अत्र ज्ञाने विधिना किं प्रयोजनं? विधिर्न अपेक्षते इत्याशंक्य इति आशंका। तस्य उत्तरत्वेन अग्रिमः श्लोकः उत्तरश्लोकम् अवतारयति। आदौ आशंका प्रस्तूयते। स्यात् प्रवृत्तिः अंतरेणापि विधिं लोकवत् इति चेत्। अस्य प्रश्नस्य अयमाशयः यत् पूर्वं व्याख्याने उक्तं वर्तते। इदानीं पूर्वपक्षी ब्रूते सत्यम् अज्ञाननिवृत्तिमात्ररूपं चेत् कैवल्यं तदा एवं स्यात्। पूर्वपक्षी ब्रूते सत्यं यद्भवता उक्तम् ज्ञानम् अज्ञानं निवर्तते इत्येतत्तु अन्वयव्यतिरेकाभ्यां ज्ञातुं शक्यते। किन्तु एवं तदा एव स्यात् यदा अज्ञाननिवृत्तिमात्रं कैवल्यं भवति। कैवल्यं नाम अज्ञाननिवृत्तिमात्रं चेत्
भवता यदुक्तं तद्मया अभ्युपगम्येत। किन्तु तथा नास्ति। न तु एवं। कैवल्यम् इत्युक्ते मोक्षः। मोक्षो नाम अज्ञाननिवृत्तिमात्रो न भवति। किं तर्हि अशरीरत्वलक्षणस्य कैवल्यस्य। कैवल्यं नाम अशरीरत्वलक्षणं भवति। शरीरान् मुक्तिरूपं भवति कैवल्यम्। इतः परं मम शरीरम् एव नास्ति ईदृशं भवति कैवल्यम्। ईदृशं कैवल्यं कदा भवति? जीवितकाले न भवितुमर्हति। देहपातोत्तरकालीनतया ईदृशं कैवल्यं देहपात उत्तरकालीनं भवति। शरीरपातादूर्ध्वम् ईदृशं कैवल्यं भवति। तस्मात् यत् कैवल्यं वर्तते तत् अदृष्टफलं भवति। अदृष्टफलत्वात् मोक्षः अदृष्टफलं भवति। मोक्षः नाम अदृष्टं किञ्चित् फलं, दृष्टं न भवति। अस्मिन्नेव जन्मनि जीवन्नेव अस्माभिरनुभवितुं न शक्यते। मरणादूर्ध्वम् एव अस्माभिः प्राप्तुं शक्यते। अयं पूर्वपक्षः। एतत् स्मर्तव्यमस्माभिः। तस्मात् ज्ञानस्य अन्वयव्यतिरेकाभ्यां तत्साधनत्वावगमानुपपत्तेः। अन्वयव्यतिरेकाभ्यां ज्ञानमेव तत्साधनम् इति अस्माभिः अवगन्तुं न शक्यते। कुतः? तस्य अदृष्टफलत्वात्। इदानीं सिद्धान्ती पृच्छेत् किन्तु जीवन्मुक्तिरप्यस्ति इति। जीवन्नेव मोक्षः प्राप्तुं शक्यते इति वयं ब्रूमः खलु। पूर्वपक्षी ब्रूते जीवन्मुक्तिनामकं किञ्चित् नास्ति। जीवन्मुक्तेश्च परिभाषामात्रत्वादित्याह। या जीवन्मुक्तिः इत्युच्यते सा तु युष्माकं परिभाषामात्रं भवति। युष्माकं वेदान्तिनाम् अद्वैतिनाम् ईदृशी परिभाषा वर्तते। शास्त्रे तथा किमपि नास्ति। शब्दमात्रं भवतां किञ्चिदुच्यते। भवता इत्युक्ते सिद्धान्तिना तादृशः शब्दः कदाचित् प्रयुज्यते। वस्तुतः जीवन्मुक्तिः नास्ति इत्यभिप्रायः। अन्तरेण इति। अन्तरेण विधिं मोहाद् यः कुर्यात् साम्परायिकम् न तत्स्यादुपकाराय भस्मनीव हुतं हविः। साम्परायिकं नाम पारलौकिकफलं कर्म। यत्फलं परलोके फलं प्रयच्छति तादृशं कर्म। तादृशं कर्म इत्युक्ते तादृशं साधनं। यद्यपि यदि ज्ञानम् अत्र पूर्वपक्षिणा किं विवक्षितं, यदि ज्ञानम् इति किञ्चित् साधनं वर्तते तत् साम्परायिकमेव स्यात् इत्यभिप्रायः। तस्मात् ज्ञानं नाम किमपि नास्ति। मोक्षसाधनभूतं ज्ञानम् इति नास्त्येव इति पूर्वपक्षिणः आशयः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शान्तिः शान्तिः शान्तिः। हरिः ओम। श्री गुरुभ्यो नमः। हरिः ओम।